तच्च स्ववृत्ति असाधारणो धर्मः स्ववृत्ति असाधारणो धर्मो नाम भेद विशिष्टः यः तदन्यत्वं तादात्म्यम् इति अग्रे एव मया एव अयं विषयः वक्ष्यमाणः वर्तते। स विषयः पश्चात् विचारयिष्यते। इदानीम् अभेदस्य किं स्वरूपं वर्तते इति अस्माभिः आगतमासीत्। तत्र स्वरूप संबंधावच्छिन्न भेदत्वावच्छिन्न भेदनिष्ठ प्रतियोगिता निरूपक अभावः अयम् अर्थः कर्तुं न शक्यते, यतोहि अयम् अर्थः अप्रसिद्धः वर्तते। यदा अप्रसिद्धार्थकस्य विधानं ऋषिणा क्रियेत तदा तस्य अप्रामाण्यं स्यात्। बन्ध्यासुतः न प्रसिद्धः। यदि बन्ध्यासुत अर्थे यदि विभक्तेः विधानं स्यात् तदा अप्रसिद्धार्थ प्रतिपादकत्वेन विभक्ति विधानस्य अप्रामाण्यापत्तिः। तस्मात् इदानीं यः अर्थः प्रसिद्धः प्रमितश्च तस्मिन्नेव अर्थे विभक्तेः विधानं कर्तव्यम्। इदानीं भेदत्वावच्छिन्नाभावः न प्रसिद्धः, अतः तत्रार्थे विभक्तेः विधानं कर्तुं न शक्यते इति भट्टाचार्याणाम् आशयः। तदुपरि वच्चाझा महोदयैः यः गूढार्थतत्त्वालोके विचारः कृतो वर्तते तस्य विचारस्य अन्यत् किं प्रयोजनमस्ति इति तु अहं निरूपयामि। अद्य इदानीं यत् निरूपयामि तत् छात्राणां कृते विशेषतः विभक्त्यर्थ इत्युक्ते मैथमेटिक्स। इदानीं विभक्त्यर्थ विचारे मैथमेटिक्स इत्यस्य कथम् उपयोगः एवञ्च तद् उपयुज्य अत्र अभेद निर्णये कथम् उपकारः भवति इति ईषत् किञ्चित् छात्राणाम् अवबोधाय अहं निरूपयामि। अत्र सर्वेषां निवेशानां कृते मया आङ्ग्लभाषायाः कश्चन वर्णः कल्पितः वर्तते। प्रायः न्यायशास्त्रे 16 शक्तयः भवन्ति। प्रतियोगिता, नियोगिता, निरूपकता, अवच्छेदकता, अवच्छेद्यता, विषयता, विषयिता। तासां शक्तीनाम् अवगमनाय एतादृशानि 16 चिह्नानि कल्पितानि वर्तन्ते। वस्तुतः इमानि चिह्नानि मया न कल्पितानि। अस्माकं ये गुरवः पंडित विश्वनाथ दातार शास्त्रिणः आसन् तेषां पार्श्वे प्रायः 20 वर्षेभ्यः प्राक् यदा मया न्यायशास्त्रम् अधीतं तदानीम् इमे सर्वेपि विचाराः पूज्येभ्यः गुरुचरणेभ्यः मया अभिगताः वर्तन्ते। इदानीं किमस्ति, पर्याप्ति निवेशः करणीयो वर्तते। तर्हि क्वचिदपि पर्याप्ति निवेशस्य किं तात्पर्यं भवति, यत् कश्चन पुरुषः वर्तते, स यदि एकस्मिन् स्थाने गन्तुमिच्छति तर्हि तस्य स्थाने तस्य कृते यद् स्थानं कल्पितं तस्य परिमाणं वर्तते 2 स्क्वायर फीट। तर्हि अपरः यः छात्रः वर्तते तत्समकक्षः सोऽपि कथयेत् मम कृतेपि स्थानं 2 स्क्वायर फीट एव अपेक्षते। तर्हि इदानीम् एकस्य छात्रस्य यद् स्थानं वर्तते तस्य यत् परिमाणम् अपरस्य छात्रस्य स्थानस्यापि परिमाणं तदेव भवति, तदा इक्वल भवति उभयोः स्थानम्। यदा ईषदपि न्यूनाधिक्यं भवति तदा उभयोः छात्रयोः स्थानम् इक्वल न भवति इति लोके स्थितिः। इदानीं पर्याप्ति निवेशस्य किं प्रयोजनं, तर्हि यस्य पर्याप्ति यत्र निवेश्यते तत्र उभयोः स्थानम् इक्वल भवेत् इति धिया नैयायिकैः पर्याप्तिः निवेश्यते। यथा पश्यन्तु, ए इत्यस्य पर्याप्तिः
बी इत्यत्र निवेश्यते तर्हि ये यस्मिन् देशे तिष्ठति तस्य देशस्य यत् परिमाणं तत् परिमाणम् एव बी इत्यस्यापि स्यात् इत्यभिप्रायेण पर्याप्तिः निवेश्यते इति लौकिकदृष्टान्तरीत्या अहं वदामि। पर्याप्तिनिवेशस्य इदानीं लोकेऽपि तस्य स्थानं 2a स्क्वायर फीट वर्तते तर्हि अपरस्य छात्रस्य स्थानमपि 2a स्क्वायर फीट परिमितमस्ति इति परीक्षणाय कश्चन यत्नः क्रियते वा क्रियते न वा यत्नः क्रियते एव अस्य छात्रस्य स्थानं 2a स्क्वायर फीट वर्तते तर्हि तस्य छात्रस्य स्थानं 2a स्क्वायर फीट अस्ति न वा इति ज्ञानाय संदेह निवृत्त्यर्थं वा तस्य परिमापनं क्रियते न वा परिमापनं क्रियते तर्हि अत्रापि परिमापनं कर्तव्यम्। शास्त्रे परिमापनं किमर्थं कर्तव्यं तर्हि कथं करणीयं तर्हि अस्य यदि पर्याप्ति अत्र निवेश्यते तर्हि किं वक्तव्यं ए इत्यस्य पर्याप्तिः बी इत्यत्र निवेश्यते तेन किं कः अर्थः अभिप्रेतः ए इत्यस्य यद् स्थानं वर्तते तत् परिमितमेव इत्युक्ते ए यदि 1 स्क्वायर फीट मध्ये तिष्ठति चेत् बी अपि 1 स्क्वायर मध्ये एव तिष्ठेत् तदा उभयोः पर्याप्ति इत्युक्ते लोके कथं व्यवहारः क्रियते मम कृते तावत् स्थानम् अपेक्षते तर्हि अत्र अहं यदि उपविशामि चेत् मम स्थानं पर्याप्तम् अस्ति इति उच्यते खलु। तद्वदेव ए इत्यस्य पर्याप्ति यदि बी इत्यत्र निवेशनीया चेत् शास्त्रीया काचित् प्रक्रिया सा प्रक्रिया अत्यन्तं सरला केवलं शब्दश्रवणे एव क्लेशः वर्तते अवगमने न क्लेशः। अत्र पश्यन्तु ये वर्तते तर्हि ए इत्यस्य पर्याप्ति अत्र निवेशनीया अस्ति तर्हि एवं पर्याप्ति इत्युक्ते कश्चन सम्बन्धः एवं भी सम्बन्धः भवति। ए इत्यस्य पर्याप्ति यदि बी इत्यत्र निवेश्यते चेत् बी सम्बन्धः भवति। कथं इयं पर्याप्ति वर्तते सम्बन्धः सम्बन्धस्य एकः प्रतियोगी भवति अपरः अनुयोगी भवति। तर्हि यदि ए पर्याप्ति सम्बन्धेन अत्र तिष्ठति तर्हि अयं यः दण्डः वर्तते अस्य दण्डस्य नाम अस्ति पर्याप्ति एवं अवगम्यताम्। तर्हि पर्याप्ति सम्बन्धस्य प्रतियोगी वर्तते ए अनुयोगी वर्तते अस्य नाम दद्मः सी। तर्हि अस्य पर्याप्ति सम्बन्धस्य प्रतियोगी अस्ति ए अनुयोगी वर्तते सी एवं खलु। तर्हि इयं पर्याप्ति कथम् अस्ति ए प्रतियोगिक पर्याप्ति अस्याः पर्याप्तेः अनुयोगी कः अस्ति सी। तर्हि अनुयोगिता कुत्र अस्ति सी इत्यत्र। तर्हि ए प्रतियोगिक पर्याप्ति अनुयोगिता कुत्र आगता सी। अधुना सी इत्यस्य या संख्या भवति सा अनुयोगितावच्छेद पर्याप्ति अनुयोगितावच्छेदक इति कथ्यते। तर्हि सी वर्णः एकः वर्तते तर्हि इदानीम् अनुयोगितावच्छेदको धर्मः 1 एकत्वम्। तर्हि ए प्रतियोगिक पर्याप्ति अनुयोगितावच्छेदको धर्मः एकत्वम् एवमस्ति खलु। यदि बी अपि पर्याप्ति सम्बन्धेन अत्रैव तिष्ठति तर्हि इदमपि एकम् अत्रापि पर्याप्ति सम्बन्धं लिखामः। तर्हि अत्र यथा ये प्रतियोगिक पर्याप्ति अनुयोगितावच्छेदकम् एकत्वम् अस्ति खलु। तर्हि इतः यदि अत्र आगच्छामश्चेत् बी प्रतियोगिक पर्याप्ति अनुयोगितावच्छेदकम् एकत्वम्। तर्हि इदानीं ये इत्यस्य यत् स्थानं वर्तते तस्य इत्युक्ते परिमापः एकत्वं वर्तते। तर्हि बी इत्यस्य यद् स्थानमस्ति तस्य परिमापः एकत्वं। तर्हि उभयोः स्थानयोः समता जाता न वा। तर्हि ए इक्वल बी भवति। इक्वल इत्युक्ते स्थानदृष्ट्या। तदा कथं वदामः अत्र पश्यन्तु इतः आगतम् अत्र आगतम् एतदनन्तरम् अत्र गतम्
अत्र सी इत्यत्र द्वयोः प्रतियोगिता अनियोगिता तिष्ठति। अस्याः पर्याप्तेः अनियोगिता एवञ्च अस्याः पर्याप्तेः अनियोगिता। उभयोः अनियोगितयोः अवच्छेदकः धर्मः एकः। तर्हि ये प्रतियोगिक पर्याप्त्यनियोगितावच्छेदक एकत्वावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगित्वं कुत्र गतं? धी इत्यत्र गतम्। एवमेव यस्य पर्याप्ति यत्र निवेशनीया अनेन मार्गेण पर्याप्ति निवेशनीया। इदानीं किमस्ति? यदि ए इत्यस्य पर्याप्ति बी इत्यत्र निवेशिता चेत् भवतां बुद्धौ कः अर्थः जातः? ए इत्यस्य यद् स्थानं वर्तते बी इत्यस्यापि तदेव स्थानं स्यात्। यदि ए एक जगह रहता है एक स्थान में तो बी भी एक ही अस्ति। एतद् अभिप्रायेण पर्याप्ति निवेशिता। अत्र प्रकृते अनुसरामः प्रकृतम् अनुसरामः। संख्या स्यात् तदा एव परिगणना कर्तुं शक्यते। यदि संख्या न स्यात् चेत् परिगणना कर्तुं न शक्यते। एवमेव भवेत्। अतः पर्याप्त्यनियोगितावच्छेदको धर्मः संख्या एव। तदा एव इदानीम् अस्याः ए इत्यस्य पर्याप्ति बी इत्यत्र अस्ति न वा इति ज्ञातुं शक्यते। तर्हि अत्र अवच्छेदकता पर्याप्ति प्रतियोगितायां निवेश्यते। तर्हि अत्र ए बी अस्ति किन्तु भवद्भिः छात्रैः ए बी इति न वक्तव्यम्, अवच्छेदकता प्रतियोगिता इति वक्तव्यम्। एकवारम् अभ्यस्यतां सकृत्। ए पर्याप्ति बी इत्यत्र निवेशनीया चेत् कथं वदामः? ए प्रतियोगिक पर्याप्त्यनियोगितावच्छेदक एकत्वावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगित्वं बी इत्यत्र इति शास्त्रीयः निवेश प्रकारः। इदानीम् अवच्छेदकता प्रतियोगी अवच्छेदकता पर्याप्ति प्रतियोगितायां निवेशनीया चेत् कथं वक्ष्यामः? ये इत्यस्य स्थाने अवच्छेदकता इत्यस्य उच्चारणं करणीयं। तर्हि अत्र कथं वदामः? अवच्छेदकता प्रतियोगिक पर्याप्त्यनियोगितावच्छेदक रूपावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगित्वम् अवच्छेदकता। अत्र वयम् एकत्वं द्वित्वं वा न वदामः, यतोहि अस्माकम् इदानीं ज्ञानं नास्ति यत् अवच्छेदकता प्रतियोगिक पर्याप्त्यनियोगितावच्छेदकं किमस्ति, रूपं किं वर्तते इति ज्ञानं नास्ति। यदा लक्ष्ये गच्छामः तदा वयं ज्ञातुं प्रभवामः यत् अवच्छेदकता यदि एकस्मिन् एव तिष्ठति चेत् अवच्छेदकता प्रतियोगिक पर्याप्त्यनियोगितावच्छेदकं रूपम् एकत्वम्। यदि अवच्छेदकता द्वयोस्तिष्ठति चेत् अवच्छेदकता प्रतियोगिक पर्याप्त्यनियोगितावच्छेदकं रूपं द्वित्वम्। तर्हि यदि अवच्छेदकता द्वयोः तिष्ठति पर्याप्ति सम्बन्धेन तर्हि प्रतियोगिता अपि द्वयोः एव तिष्ठेत् तदा एव अवच्छेदकता पर्याप्ति प्रतियोगितायाम् अस्ति इति वक्तुं शक्यते। किन्तु कया रीत्या वक्तव्यं चेत् अवच्छेदकता अत्र एकत्वम् इत्यस्य स्थाने रूपम् इति वक्तव्यम्। तर्हि अवच्छेदकता प्रतियोगिक पर्याप्त्यनियोगितावच्छेदक रूपावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगित्वं प्रतियोगितायाम् एवं खलु। तर्हि अत्र अवच्छेदकता पर्याप्ति प्रतियोगितायां निवेश्यते तदा एवं वक्तव्यम्। यदि आधेयता पर्याप्ति संसर्गतायां निवेश्यते तदा केवलम् अवच्छेदकता शब्दम् अपसार्य आधेयता शब्दस्य उच्चारणं करणीयम्। अन्यत् किमपि कठिनं नास्ति। केवलं पूर्वं ए इत्यस्य पर्याप्ति बी इत्यत्र निवेशिता तदा ए प्रतियोगिक पर्याप्ति एवं उक्तम्। यदा अवच्छेदकता इत्यस्य पर्याप्ति प्रतियोगितायां निवेशिता तदा अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपावच्छिन्नानियोगिता का पर्याप्ति प्रतियोगित्वं प्रतियोगिता।
यदा अत्र अवच्छेदकता पर्याप्ति संसर्गतायां निवेश्यते तदा कथं वक्तव्यम्? अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपावच्छिन्नानियोगिता का पर्याप्ति प्रतियोगित्वं संसर्गतायाम् एवं वक्तव्यम्। तर्हि अयं पर्याप्ति निवेशस्य प्रकारः वर्तते। इदानीम् उभयाभावस्य अग्रहणाय अवच्छेदकता पर्याप्ति प्रतियोगितायां निवेश्यते। कुत्र? तर्हि भेद अभाव भेदत्व अत्र अभावस्य प्रतियोगिता अस्ति भेदे। तर्हि अत्र लिखामः प्रतियोगिता। तर्हि अत्र प्रतियोगितावच्छेदकता वर्तते भेदत्वे। इदानीं भेदत्वनिष्ठायावच्छेदकता तस्याः अवच्छेदकतायाः पर्याप्ति निवेश्यते प्रतियोगितायां। तर्हि किं द्रष्टव्यम्? अवच्छेदकता यत्र तिष्ठति तस्य पदार्थस्य या संख्या सा एव संख्या प्रतियोगिता यत्र तिष्ठति तत्रापि भवेत्। एवं खलु? तर्हि अत्र अवच्छेदकता यदि पर्याप्ति संबंधेन भेदत्वे वर्तते तर्हि अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदकं रूपं भवति एकत्वम्। एकत्वम् प्रतियोगिता अपि कुत्र तिष्ठति पर्याप्ति संबंधेन? भेदे। अयमपि एकः वर्तते। तर्हि प्रतियोगिता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदकं रूपं भेदगत एकत्वम्। उभयत्रापि एकत्वं जातं न वा? तर्हि एवं वक्तुं शक्यते अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपावच्छिन्नानियोगिता का पर्याप्ति प्रतियोगित्व प्रतियोगित्ववत् प्रतियोगिता निरूपको अभावः भेदाभाव पदेन विवक्षितो वर्तते। इदानीं भेदत्वेन घटत्वेन वा उभयाभावः व्यावर्तयितुं शक्यते। कथं? यदि उभयाभावः विद्यते भेद घटोभयाभावः अभावः अभावस्य प्रतियोगी वर्तते भेद घटोभयं। प्रतियोगिता अत्र अस्ति। प्रतियोगिता इयं प्रतियोगिता त्रिषु स्थलेषु वर्तते। भेदे अस्ति, घटे वर्तते, भेद घटोभयस्मिन् च वर्तते। प्रतियोगितावच्छेदकमपि भेदत्वं घटत्वं एवं च उभयत्वम्। अत्र त्रिषु अवच्छेदकता वर्तते। भेदत्वे घटत्वे भेद घटोभयत्वे च। तर्हि अत्र अस्माकं अभावः कीदृशः अपेक्षितः आसीत्? एकत्वावच्छिन्नानियोगिता का पर्याप्ति प्रतियोगी अवच्छेदकता का अभावः अस्माकं विवक्षितः आसीत्। एतादृशः अभावः यस्य अभावस्य अवच्छेदकता केवलम् एकत्वावच्छिन्ने एव तिष्ठेत् तादृशः अभावः अस्माकम् अभिप्रेतः आसीत् भट्टाचार्याणाम्। इदानीम् उभयाभावः धर्तुं न शक्यते यतोहि अभावीय प्रतियोगिता वर्तते भेदे घटे उभयस्मिन्। एवं च प्रतियोगितावच्छेदकत्वं भेदत्वे घटत्वे उभयत्वे। यदि अवच्छेदकता पर्याप्ति संबंधेन अस्ति चेत् त्रिषु वर्तते तर्हि अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपम् उभयाभावस्थले त्रित्वम् भेदत्व घटत्व भयत्व इत्येतत् तृतीय पर्याप्ता अवच्छेदकता वर्तते। तर्हि अत्र अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपम्
त्रित्वम् अस्माकं कीदृशम् अपेक्षते अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपम् एकत्वम् अपेक्षते अतः उभयाभावः धर्तुं न शक्यते तस्मात् उभयाभावस्य प्रसिद्धत्वेपि एकत्वावच्छिन्नानियोगिता पर्याप्ति प्रतियोग्य अवच्छेद्य अवच्छेदकता निरूपिता अवच्छेद्यतावत् प्रतियोगिता निरूपकः अभावः अप्रसिद्ध एव इति कृत्वा भट्टाचार्यैः तथा अप्रसिद्ध्यापत्तिः दत्ता किन्तु एतादृश निवेशे क्रियमाणैः इदानीं यः अभावः गृह्यते यस्य अभावस्य प्रतियोगितावच्छेदकता एकस्मिन्नेव तिष्ठति प्रतियोगितापि एकस्मिन्नेव तिष्ठति एवञ्च इदानीं प्रतियोगितावच्छेदकतायाः स्थानम् एकम् इदानीं प्रतियोगितायाः अपि अधिकरणम् एकम् यदि उभयोः अधिकरणम् एकं जातं तर्हि अवच्छेदकता स्थान इक्वल प्रतियोगिता स्थानं जातं वा तर्हि सः अभावः अस्माभिः धर्तुं शक्यते सः अभावः कः अस्ति चेत् स्वरूप संयोगो भय संबंधेन भेदाभावः अयम् अभावः गृहीतः भेदः स्वरूप संबंधेन एव तिष्ठति संयोग संबंधेन न तिष्ठति अतः अयं संबंधः व्यधिकरण संबंधः व्यधिकरण संबंधः इत्युक्ते येन संबंधेन पदार्थः क्वचिदपि न तिष्ठति तर्हि तस्य पदार्थस्य सह संबंधः व्यधिकरण संबंधः अत्र किञ्चन उदाहरणं दत्तं इदं वस्तु वर्तते अत्र संयोग संबंधेन तिष्ठति तर्हि इदं वस्तु संयोग संबंधेन तिष्ठति तद्वत् घटत्वं जातिः वर्तते सा जातिः केनचित् संबंधेन तिष्ठेत् सा जातिः समवाय संबंधेन तिष्ठेत् एवं खलु संयोग संबंधेन घटत्वं क्वचिदपि न तिष्ठति तर्हि इदानीं घटत्वस्य संयोग संबन्धः व्यधिकरण संबन्धः एवमेव भेदः अभावः वर्तते अभावश्चतुर्विधः तर्कसङ्ग्रहे भवद्भिः पठितं स्यात् तर्हि अभावः अपि एकः भेदः अपि एकः अभावः वर्तते सः स्वरूप संबंधेन तिष्ठति संयोग संबंधेन क्वचिदपि न तिष्ठति अतः स्वरूप संयोगो भय संबंधः इदानीम् अस्य भेदस्य व्यधिकरण संबंधः व्यधिकरण संबंधः अवच्छिन्न प्रतियोगिता का अभावः सर्वत्र प्रसिद्धो भवति इदानीम् अत्र अभावपदेन यादृश अभावः भट्टाचार्याणाम् अभिप्रेतः अयमपि अभावः तादृशः भवति कथम् अत्र अस्य अभावस्य प्रतियोगिता वर्तते अत्र भेदे प्रतियोगितावच्छेदकम् अस्ति भेदत्वम् अत्र अवच्छेदकता वर्तते तर्हि अवच्छेदकता कुत्र अस्ति भेदत्वे एवञ्च अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपम् एकत्वम् प्रतियोगिता कुत्र अस्ति भेदे तर्हि अत्रापि यथा प्रतियोगिता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपम् एकत्वम् अत्रापि अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपम् एकत्वम् तर्हि उभयोः अवच्छेदकताधिकरण प्रतियोगिताधिकरण उभयोः अवच्छेदकता प्रतियोगितयोः अधिकरणस्य संख्या एका जाता तर्हि इदानीम् अत्र पर्याप्ति आगता तर्हि अयम् अभावः कीदृशः वर्तते
एकत्वावच्छिन्ना नियोगिता का पर्याप्ति प्रतियोगी अवच्छेदकता निरूपितावच्छेद्यतावती या प्रतियोगिता तादृश प्रतियोगिता निरूपकः अभावः अयम् अभावः वर्तते। अतः एतद् अभावपदेन स्वरूप संयोगोभय संबंधेन भेदाभावः धर्तुं शक्यते। अयमपि अभावः इदानीं प्रसिद्धः वर्तते। तर्हि भट्टाचार्यैः अभेदस्य यदि भेदाभावः तदा न प्रसिद्धिः भवति इति कथम् आपादितं? तर्हि अत्र बच्चाझा महोदयैः उच्यते सत्यम् अत्र यद्यपि यः अभावः परिस्कृतो वर्तते तेन परिस्कृतेन अभावेन अस्य ग्रहणं कर्तुं शक्यते, किन्तु अत्र या प्रतियोगिता वर्तते अभावस्य या प्रतियोगिता अस्याः प्रतियोगितायाः अवच्छेदकौ द्वौ धर्मौ भेदत्वम् एवञ्च सम्बन्धः सर्वत्रापि प्रतियोगितावच्छेदकौ द्वौ धर्मौ भवतः प्रतियोगितायाः अवच्छेदकौ द्वौ भवतः धर्मः सम्बन्धश्च। तर्हि अत्र किं कृतं पूर्वपक्षिणा धर्मस्तु एकः गृहीतः सम्बन्धः द्वौ गृहीतः। अत्र एकस्य सम्बन्धस्य व्यावृत्तिः करणीया वर्तते। तस्मात् अत्र अवच्छेदकता पर्याप्ति यथा प्रतियोगितायां निवेशिता तदवत् अवच्छेदकता प्रतियोगिक संसर्गतायामपि निवेश्यते। अवच्छेदकता पर्याप्ति संसर्गतायामपि निवेश्यते। अत्र पश्यन्तु उभय संसर्गः वर्तते। तर्हि संसर्गता स्वरूप संबंधे भी वर्तते संयोग संबंधे भी वर्तते एवं स्वरूप संबंधो भय संबंधे भी अस्ति संसर्गता। इदानीं संसर्गता यदि अत्र अस्ति तर्हि संसर्गतावच्छेदकता संसर्गे तिष्ठति। संसर्गः यदि प्रतियोगितायाः अवच्छेदकः तर्हि प्रतियोगितावच्छेदकता संसर्गनिष्ठा। यदि धर्मः अवच्छेदको भवति तर्हि प्रतियोगितावच्छेदकता धर्मनिष्ठा। तद्वत् यदि सम्बन्धः संसर्गः प्रतियोगितायाः अवच्छेदको भवति तर्हि प्रतियोगितावच्छेदकता संसर्गनिष्ठा। तर्हि अत्र या संसर्गनिष्ठावच्छेदकता वर्तते तस्याम् अवच्छेदकतायां भेदत्वनिष्ठावच्छेदकता पर्याप्ति निवेश्यताम् अथवा भेदनिष्ठ प्रतियोगिता पर्याप्ति निवेश्यताम्। उभयथापि निवेशे कृते दोषवारणं भवति। पश्यन्तु अत्र कथं वर्तते अत्र अभावः अस्ति अभावस्य प्रतियोगी भेदः वर्तते अत्र प्रतियोगिता। यदि प्रतियोगिता पर्याप्ति संसर्गतायां निवेश्यते चेत् कः अर्थः स्यात्? प्रतियोगिता जितने में रहती है संसर्ग निष्ठावच्छेदकता को भी उतने में ही रहनी चाहिए। यतः अभावीय प्रतियोगिता पर्याप्ति संसर्ग निष्ठावच्छेदकतायां निवेश्यते। पूर्वं धर्मनिष्ठावच्छेदकता पर्याप्ति प्रतियोगितायां निवेशिता आसीत्। इदानीं प्रतियोगिता पर्याप्ति संसर्गनिष्ठावच्छेदकतायां निवेश्यते चेत् कः अर्थः? प्रतियोगिता प्रतियोगिक अनियोगितावच्छेदको धर्मः यद्रूपं भवति तदेव रूपम् इदानीं संसर्गनिष्ठावच्छेदकता प्रतियोगिक पर्याप्ति अनियोगितावच्छेदक रूपमपि तदेव स्यात्। इदानीं पश्यन्तु अत्र कदा यदा प्रतियोगिता पर्याप्ति संसर्गनिष्ठावच्छेदकतायां निवेश्यते तदा। इदानीम् अभावीया या प्रतियोगिता अत्र वर्तते इयं प्रतियोगिता पर्याप्ति संबंधेन भेदे वर्तते चेत् प्रतियोगिता प्रतियोगिक पर्याप्ति अनियोगिता भेदनिष्ठा अनियोगितावच्छेदक रूपं भेदगत एकत्वम्। तर्हि अत्रापि संसर्गनिष्ठा यावच्छेदकता सा पर्याप्ति संबंधेन संसर्गे स्थापनीया अस्ति। तर्हि संसर्गनिष्ठावच्छेदकता प्रतियोगिक पर्याप्ति अनियोगितावच्छेदक
रूपम अत्र एकत्वं न लभ्यते। स्वरूप संबंधगत रूपम एकम, संयोग संबंधगत रूपम द्वितीयम, एवं च उभय संबंधगत रूपम तृतीयम, एवं च स्वरूप संयोगोभय संबंधगत तृत्वम अत्र अनियोगितावच्छेदक रूपम लभ्यते। अस्माकं किम अपेक्षते? एकत्वम। अतः इदानीं यदा प्रतियोगिता पर्याप्ति संसर्ग निष्ठावच्छेदकतायां निश्चियते तदा स्वरूप संयोगोभय संबंधेन भेदाभावः कर्तुं न शक्यते। यतोहि एतद् अभावीय प्रतियोगितायाः अवच्छेदकः यः सम्बन्धः तन्निष्ठायावच्छेदकः सा त्रिषु पर्याप्ति संबंधेन वर्तते। अतः उभय संबंधेन भेदाभावः गृह्यते। तदा भेदाभावीय प्रतियोगितावच्छेदकता प्रतियोगिक पर्याप्ति अनियोगितावच्छेदक रूपं त्रित्वं भवति। अस्माकं तु अभावीय प्रतियोगिता प्रतियोगिक पर्याप्ति अनियोगितावच्छेदक रूपम् एकत्वम् अपेक्षते। अतः अनेन अभावेन अयम् अभावः हर्तुं न शक्यते। इयम् इतरवारक पर्याप्ति इति कथ्यते। यतोहि अस्य व्यावृत्तिः न करणीया अस्ति, केवलम् इतरस्य अस्य व्यावृत्तिः करणीया वर्तते। यदि स्वरूप संबंधेन भेदाभावः क्रियते तर्हि पश्यन्तु तस्य संग्रहः भवति, व्यावृत्तिः न भवति। यतोहि अत्र अभावस्य प्रतियोगिता वर्तते, अस्याः प्रतियोगितायाः अवच्छेदक संबंधः स्वरूप संबंधः, एवं च स्वरूप संबंध निष्ठा यावच्छेदकता तत् प्रतियोगिक पर्याप्ति अनियोगिता स्वरूप संबंधे अनियोगितावच्छेदक रूपम् एकत्वम्। अत्रापि प्रतियोगिता प्रतियोगिक पर्याप्ति अनियोगितावच्छेदक रूपम् एकत्वम्। अत्रापि संसर्गता निष्ठावच्छेदकता प्रतियोगिक पर्याप्ति अनियोगितावच्छेदक रूपम् एकत्वम्। तर्हि अस्य संग्रहो भवति, किन्तु स्वरूप संबंधेन भेदाभावस्तु अप्रसिद्ध एव। तथा सति भट्टाचार्याणां दोषः सम्यक् एव अस्ति इति कृत्वा इदानीम् उभयोः व्यावृत्तिः जाता। इतः परम् आशंका जया टीकायां जयदेव मिश्रैः कृता वर्तते। ताम् आशंकां किञ्चित् निरूपयामि। प्रतियोगितायां प्रतियोगी वृत्ति धर्मावच्छिन्नत्वं निश्चियते तदा न्यूनवारक पर्याप्ति इति कथ्यते। तर्हि विशिष्य न्यूनवारक पर्याप्ति यत्र अस्ति, इतरवारक पर्याप्ति यत्र इतरस्य व्यावृत्तिः भवति, यया पर्याप्त्या इतरस्य व्यावृत्तिः भवति सा पर्याप्ति इतरवारक पर्याप्ति। यया पर्याप्त्या न्यूनस्य व्यावृत्तिः भवति सा पर्याप्ति न्यूनवारक पर्याप्ति। तर्हि इदानीं कुत्र कस्याः पर्याप्तेः निवेशे कस्य वारणं भवति इति भवद्भिः स्वयमेव अवगन्तव्यं। तेन इयं न्यूनवारक पर्याप्तिः अस्ति, इयम् इतरवारक पर्याप्तिः अस्ति इति अवगन्तुं शक्यते तद् लक्ष्यानुसारेण। अतः इदानीम् उभयोः पर्याप्त्योः निवेशस्य प्रकारः वच्चाधिः महोदयैः दर्शितः। इतः परं यः विचारः वर्तते यत् उभयाभावमादाय वच्चाधिः महोदयैः प्रसिद्धि दर्शिता आसीत्, अयं पूर्वपक्षः एव कथं संगच्छते इति जया टीकायां जयदेव मिश्रैः विचारः आरभ्यते। कथम्? इदानीम् उभयाभावः किमर्थम् अङ्गीकरणीयः? घटपटोभयाभावः अङ्गीक्रियते खलु। इदानीं भेदाभावस्य अप्रसिद्धत्वेपि भेदघटोभयाभावः प्रसिद्धः इति कृत्वा इदानीं भेदाभावोऽपि प्रसिद्धः, तथा सति एव दोषः दत्तः खलु। तद्दोषवारणाय न्यूनवारक पर्याप्ति इतरवारक पर्याप्ति इत्येवं रीत्या बहुधा निवेशः कृतः, महान् प्रपञ्चः कृतः, विचारश्च कृतः। तदपेक्षया इदानीम् उभयाभाव एव नाङ्गीक्रियते। इदानीम् उभयाभाव एव किमर्थम् अङ्गीकार्यः? यतोहि प्रत्येकाभावनिर्वाहे सति उभयाभाव इत्युक्ते घटभेदोभयाभावः अथवा घटपटोभयाभावः। अत्र मंचे कश्चन नर्तकः अस्ति, तर्हि नर्तकाभावः वर्तते। बालकः दृश्यते, तर्हि बालकाभावः वर्तते। इदानीं नर्तकाभावेन बालकाभावेन च नर्तकवादोभयाभावस्य
सिद्धत्वेन प्रत्येकाभावापेक्षया विलक्षणः उभयाभावः किमर्थम् अंगीकार्यः इति प्रश्नः। अथवा उभयाभावीय अवच्छेदकता उभयत्वे पर्याप्ति संबंधेन तिष्ठति, प्रत्येकस्मिन् पर्याप्ति संबंधेन न तिष्ठति। एवं खलु? तर्हि इदानीं घटपटो भयं नास्ति इति प्रतीति साक्षिकाय घटपटो भयात्यन्ताभावः, तादृशात्यन्ताभावीय प्रतियोगिता घटपटो भय तृतये एव पर्याप्ति संबंधेन तिष्ठति, प्रत्येकं पर्याप्ति संबंधेन नास्ति इति सिद्धान्तः। तत्रैव प्रश्नः कुतो नास्ति? केवलं मुखेन उच्यते खलु। इदानीम् उभयाभावस्थलेपि प्रत्येकं धर्मे पर्याप्ति संबंधेन अवच्छेदकता स्वीक्रियता, का आपत्तिः? केवलं ग्रन्थे तथा लिखितमस्ति इति धिया अस्माभिः न स्वीकरणीयं, तत्रापि उपपत्तिः करणीया खलु। उभयाभावस्थले पर्याप्ति संबंधेन अवच्छेदकता प्रत्येकं धर्मे न वर्तते, अपितु त्रिषु धर्मेषु पर्याप्ता वर्तते इति वदामः। यदि तथा नाङ्गीकुर्मश्चेत् का आपत्तिः? अथवा उभयाभावं न स्वीकुर्मश्चेत् कः दोषः? तर्हि इदानीं प्रथमदोषस्य परिहाराय मया कश्चन यत्नः कृतः, तत् इदानीं निवेदयामि। उभयाभावः कुत्र प्रतीयते? यत्र उभयाभावस्य प्रतियोगी, उभयाभावस्य द्वौ प्रतियोगिनौ भवतः, तयोर्मध्ये यदि एकः प्रतियोगी अस्ति अपरः न वर्तते, तदानीमपि उभयं नास्ति इति लोके प्रतीतिः जायते। उभयाभावस्य घटपटौ प्रतियोगिनौ स्तः, तयोर्मध्ये अत्र पश्यन्तु, अत्र डस्टर वर्तते, अत्र लेखनी नास्ति, तर्हि डस्टर सत्त्वेपि लेखनी डस्टर उभयं नास्ति, इयं प्रतीतिः भवति न वा? भवति। अतः यदि प्रत्येकाभावेनैव उभयाभावस्य निर्वाहः स्यात्, तर्हि एकस्य प्रतियोगिनः सत्त्वे उभयाभावस्य प्रतीतिः न स्यात्, किन्तु लोके भवति। उभयाभावस्य प्रतियोगिनोर्मध्ये एकस्यापि प्रतियोगिनः सत्त्वेन उभयाभावः प्रतीयते, एकसत्त्वेपि द्वयं नास्ति इति रीत्या घटसत्त्वेपि यदि पटो नास्ति चेत् घटपटो भयं नास्ति, इयं प्रतीतिः जायते। अतः प्रत्येकाभावापेक्षया विलक्षणः घटपटो भयाभावः प्रमितो वर्तते, लोकानुभवसिद्धो वर्तते। अतः प्रत्येकाभावापेक्षया उभयाभावस्य सत्ता अंगीक्रियते। अतः उभयाभावः इदानीं लोकानुभवेन प्रमितश्चेत् उभयाभावमादाय बच्चाझा महोदयैः दोषः आपादितः, तस्य परिहाराय अवच्छेदकता पर्याप्ति प्रतियोगितायां निवेशिता इति प्रथमस्य प्रश्नस्य समाधानम्। द्वितीयः प्रश्नः वर्तते यत् अवच्छेदकता त्रिषु पर्याप्ति सम्बन्धेनैव वर्तते इति कथम् अंगीक्रियते? इदानीम् अत्र पश्यन्तु, अत्र यदि अभावः गृहीतश्चेत् अवच्छेदकता अत्र घटत्व पटत्व उभयत्व इति तृतीय पर्याप्तावच्छेदकता अस्ति। अस्माभिः सम्प्रदाये श्रूयते, पठ्यते च। किन्तु इदानीं छात्राणां प्रश्नः स्यात् यत् अत्रापि पर्याप्ति सम्बन्धेन अवच्छेदकता, अत्रापि पर्याप्ति सम्बन्धेन अवच्छेदकता, अत्रापि पर्याप्ति सम्बन्धेन अवच्छेदकता, कुतो न स्वीक्रियते? यदि स्वीक्रियते चेत् पुनः उभयाभावमादाय दोषः तदवस्था। यतोहि उभयाभावस्थलेपि अभावीय प्रतियोगितावच्छेदकता भेदत्वनिष्ठा तदनियोगी तत्प्रतियोगिक पर्याप्ति अनियोगितावच्छेदकं रूपं भेदत्वगत एकत्वं, तत्रापि मूलाभावेपि अभावीय प्रतियोगितावच्छेदकता प्रतियोगिक पर्याप्ति अनियोगितावच्छेदक रूपं
भेदत्वगतम् एकत्वम् इति कृत्वा उभयोः साम्यं स्यात्। तर्हि मूलोक्त अभाव इक्वल अयमपि उभयाभावः भवितुमर्हति चेत् इदानीं दोषः तदवस्था तदर्थम् अस्माभिः किं वक्तव्यं यत् उभयाभावस्थले यदि पर्याप्ति निवेशः क्रियते चेत् अवच्छेदकता पर्याप्ति संबंधेन तृतीय पर्याप्ता एव अस्ति, प्रत्येक पर्याप्ता नास्ति इति वक्तव्यम्। इदानीं तस्य उपपत्तिः कथं भवति तर्हि उच्यते यथा स्मरणं भवति, अनुभवः भवति, तद्वदेव एकं समूहालम्बनात्मकं ज्ञानमपि भवति इति शास्त्रे समूहालम्बनात्मकम् एकं ज्ञानं स्वीकृतं वर्तते। घटः पटश्च प्रत्यक्षः इदं ज्ञानम् एककालावच्छेदेन चक्षुरिन्द्रियेण घटपटयोः प्रत्यक्षं भवितुं नार्हति। यतोहि यत्कालावच्छेदेन चक्षुरिन्द्रियस्य घटेन साकं सन्निकर्षः वर्तते तत्कालावच्छेदेन चक्षुरिन्द्रियस्य पटेन साकं सन्निकर्षः नास्ति। अतः सन्निकर्ष रूप कारणाभावेन इदानीम् एककालावच्छेदेन घटपटयोः उभयोः चाक्षुष प्रत्यक्षं न भवति इति स्थितिः। किन्तु इदानीं समूहालम्बनात्मकं ज्ञानं तु भवति। घटः पटश्च प्रत्यक्ष विषयः अथवा घटं पटञ्च प्रत्यक्षीकरोमि इति प्रतीतिः भवति। घटं प्रत्यक्षीकरोमि पटञ्च प्रत्यक्षीकरोमि, धूमं धूमाभावञ्च जानामि। इदम् एतादृशं समूहालम्बनात्मकं ज्ञानं भवति। यद्यपि धूमधूमाभावयोः सहानवस्थानरूपविरोधः तथापि विरोधसत्त्वेपि समूहालम्बनात्मक ज्ञान विषयता धूमे धूमाभावे च अनया प्रतीत्या अवगाह्यते। तस्मात् इदानीं स्मरणापेक्षया अनुभवापेक्षया च समूहालम्बनात्मकम् एकं विलक्षणं ज्ञानं शास्त्रकारैः स्वीकृतं च वर्तते। इदानीं यदि प्रत्येकस्मिन् पर्याप्ति संबंधेन अवच्छेदकता स्वीक्रियते चेत् समूहालम्बनात्मकं ज्ञानं न भवति। कथं? यतोहि त्रिषु मध्ये यदि घटत्वनिष्ठायाः अवच्छेदकतायाः अभावः, पटत्वनिष्ठायाः अवच्छेदकतायाः अभावः, घटत्वनिष्ठायाः अवच्छेदकतायाः अभावः, पटत्वनिष्ठायाः अवच्छेदकतायाः अभावः, उभयत्वनिष्ठायाः अवच्छेदकतायाः अभावः वर्तते। तदानीमपि घटपटोभयं नास्ति, एतादृशं घटं नास्ति पटं नास्ति, एतादृशं समूहालम्बनात्मकं ज्ञानं जायते। यत्र घटः वर्तते तत्र घट अभावीया घटनिष्ठा या प्रतियोगिता तस्याः प्रतियोगितायाः अवच्छेदकता घटत्वनिष्ठा न वर्तते। तदानीमपि एकसत्त्वेपि द्वयं नास्ति इति रीत्या यदि उभयाभावः गृहीतश्चेत् इदानीं घटत्वनिष्ठायाः अवच्छेदकतायाः अभावेपि घटो नास्ति भेदो नास्ति इति उभय इति पूर्वज्ञानापेक्षया एतादृशं समूहालम्बनात्मकं विलक्षणं ज्ञानं भवति। इदानीं यदि प्रत्येकस्मिन् अवच्छेदकता स्वीक्रियेत तर्हि यत्र प्रत्येक अवच्छेदकतायाः अभावः स्यात् तदा एव समूहालम्बनात्मकं ज्ञानं, यथा यत्र घटत्वनिष्ठावच्छेदकता नास्ति पटत्वनिष्ठावच्छेदकता न वर्तते तत्रैव घटो नास्ति पटो नास्ति इति समूहालम्बनात्मिका प्रतीतिः स्यात्। यत्र तु घटः वर्तते पटो नास्ति तत्र उभयाभावः प्रतीयतां नाम, किन्तु उभयाभावापेक्षया विलक्षणः विलक्षणं यद् ज्ञानं वर्तते समूहालम्बनात्मकं ज्ञानं तत् ज्ञानं तु भवितुं नार्हति। उभयाभाव विषयक ज्ञान समूहालम्बन ज्ञानयोर्मध्ये भेदः वर्तते। इदानीं यदि प्रत्येकस्मिन् पर्याप्ति संबंधेन अवच्छेदकता स्वीक्रियते तथा सति इदानीं उभयाभाव विलक्षणं समूहालम्बनात्मकं ज्ञानं न स्यात्। अतः समूहालम्बनात्मक ज्ञान सिद्ध्यर्थम् इदानीं पर्याप्ति संबंधेन तृतीय पर्याप्ता एव अवच्छेदकता स्वीकर्तव्या, न तु प्रत्येक पर्याप्ता। तथा च इदानीं विलक्षण प्रतीत्या उभयाभावः अपि
प्रमितः पर्याप्ति संबंधेन तृतीय पर्याप्ता एव अवच्छेदकता वर्तते इत्यपि इदानीं सिद्धं। किन्तु इतः परं शब्द शक्ति प्रकाशिकायां सिद्धांत लक्षणे च जगदीश तर्कालंकारैः कश्चन अन्यः सिद्धान्तः प्रतिपादितः। स च कः इति चेत् नहि प्रत्येकम् अपर्याप्तस्य समुदाये पर्याप्तिः संभवति। यदि एक तिल में, तिल आप लोगों को मालूम है ना छात्रों, तिल, एक तिल में यदि तैल नहीं है तो 1 किलो तिल में तैल आ जाएगा? नहीं आएगा। इसका एतेन किं ज्ञायते लोके इयं प्रतीतिः भवति। नहीं तिल अपर्याप्तं तैलं तिल समुदाय पर्याप्तं भवितुमर्हति। यदि प्रत्येकं तिलेषु पर्याप्तं तैलं नास्ति चेत् तिल समुदायेऽपि तैलं पर्याप्तं भवितुं नार्हति इति लोक प्रतीत्या। नहि प्रत्येकम् अपर्याप्तस्य समुदाये पर्याप्तिः संभवति इयमपि एका लौकिकी प्रतीतिः वर्तते। तर्हि अनया प्रतीत्या इदानीं प्रत्येकस्मिन्नपि अवच्छेदकता पर्याप्ति संबंधेन प्राप्ता इति जगदीश तर्कालंकाराणां मतं। तृतीय पर्याप्ता एव अवच्छेदकता वर्तते इति गदाधर भट्टाचार्याणां विभक्त्यर्थ निर्णयकाराणां च मतम्। इदानीं प्रश्नः, भट्टाचार्य मतरीत्या तु उपपादनं कृतं, किन्तु इदानीं जगदीश तर्कालंकार रीत्या कथम उपपादनं कर्तुं शक्यते? यदि जगदीशैः अपि शब्द शक्ति प्रकाशिकायां विशेषणवाचक पदोत्तर विभक्तेः अभेदार्थकत्वमेव अंगीकृतं वर्तते। इदानीं तन्मध्येपि अभेदो यदि भेदाभावः तदा अप्रसिद्धि दोषः भवितुं नार्हति, प्रसिद्ध एव। उभयाभावमादाय इदानीं सः भावः प्रसिद्ध्यति इति चेत् जगदीश तर्कालंकारमध्ये दोषवारणं कथं क्रियते इति प्रश्नः। अस्य प्रश्नस्य नहि प्रत्येकम् अपर्याप्तस्य समुदाये पर्याप्तिः संभवति, नहि अवयव अपर्याप्तं समुदाये पर्याप्ति संबंधेन सर्वत्र इदानीं घटत्वं पर्याप्ति संबंधेन न तिष्ठति। पर्याप्ति संबंधः स्वरूप संबंधः, घटत्वं समवाय संबंधेनैव तिष्ठति। यस्मिन् प्रतियोगिनी पर्याप्ति संबंध प्रतियोगिता स्थातुं योग्यता वर्तते स एव पदार्थः धर्तव्यः खलु। इदानीं पिता वर्तते, पुत्रः अस्ति, पुत्रे जनकत्व संबंधो कुतो नास्ति इति प्रश्ने किम् उत्तरम्? इदानीं पिता पुत्रयोर्मध्ये जन्यजनकभावः सम्बन्धः अस्ति खलु। जन्यत्वं कुत्र अस्ति? जनकत्वं कुत्र अस्ति? पितरि वर्तते। तर्हि नैयायिकानां मते इदानीं यदि पितुः अन्वयः पुत्रे करणीयश्चेत् जन्यत्वसम्बन्धेन क्रियते, पुत्रस्य अन्वयः यदि पितरि कर्तव्यश्चेत् जनकत्वसम्बन्धेन, तत्र जन्यत्वसम्बन्धेन कुतो अन्वयः भवति इति किमुच्यते? जन्यत्वसम्बन्धस्य योग्यता पितरि न वर्तते। लोकानुभवविरुद्धोऽयं पुत्रात् पिता जन्यो वर्तते, एवं खलु। तद्वदेव जातिः स्वरूपसम्बन्धेन व्यक्तौ तिष्ठति इति अनुभवः नास्ति। अतः घटत्वं पर्याप्ति संबंधेन घटे वर्तते इति वक्तुं न शक्यते। प्रतियोगिता, अवच्छेदकता, संसर्गता, विषयता, विषयिता इमाः शक्तयः स्वरूप संबंधेन तिष्ठन्ति, किन्तु घटः, घटत्वं, कपालं, ज्ञानं एतत् सर्वं स्वरूप संबंधेन आत्मनि पदार्थे वा न तिष्ठन्ति। कुतः न तिष्ठन्ति? लोके तथा प्रतीति नास्ति। स्वरूप संबंधेन ज्ञानवान् आत्मा इति प्रतीतिः नास्ति। सत्कार्यवादिनां मते तिष्ठति। किं सत्कार्य आचार्य सत्कार्यवादिनां नयेपि स्वरूप संबंधेन न वर्तते, तादात्म्य संबंधेनैव गुणगुणिनोः तादात्म्यमेव अङ्गीक्रियते।
कार्यकारणयोर्मध्ये इदानीं पश्यन्तु न्यायरीत्या पश्यामश्चेत् इदानीं ज्ञानं प्रति समवायसम्बन्धेन कारणं वर्तते आत्मा खलु तर्हि ज्ञानस्य समवायिकारणं किम् आत्मा एवं खलु नैय सांख्यैः इदानीं सत्कार्यवादिभिः सांख्यैः कार्यकारणयोः तादात्म्यम् अङ्गीक्रियते न वा तर्हि इदानीं गुण आत्मनोर्मध्ये तादात्म्यं प्राप्तं स्वरूपसम्बन्धः न प्राप्तः अतः तेषां अत एव नागेशभट्टैः यदा वैयाकरणमतं निरूपयिष्यामस्तदा अहं वक्ष्यामि पस्पसायां यदा अथ गौरित्यत्र कः शब्दः इति तस्य व्याख्याने उद्योतटीकायां गुणगुणिनोः जातिव्यक्त्योः तादात्म्यमेव अङ्गीकृतं वर्तते समवायसम्बन्धः नास्ति स्वरूपसम्बन्धोऽपि नास्ति वैयाकरणनयेपि जातिव्यक्त्योः तादात्म्यसम्बन्धः एव भेदग्रहः कथं भवति इति जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इति सूत्रस्य व्याख्यानावसरे महाभाष्ये उद्योतटीकायां नागेशभट्टैः प्रतिपादितं यत् तादात्म्यसम्बन्धेन भवति तादात्म्यं नाम वैयाकरणानान्वये भेदसहिष्णुरभेदः भेदः वास्तवः अभेदः अध्यस्तः तर्हि तद्भिन्नत्वे सति इत्युक्ते कस्मिन् अर्थे पर्यवसानं भेदसहिष्णुरभेद इत्यत्रैव खलु तादात्म्यम् इत्युक्ते तद्भिन्नत्वे सति तदभेदेन प्रतीयमानत्वम् इत्युक्ते भेदसहिष्णु अभेद एव तादात्म्यस्य स्वरूपम् अङ्गीकृतं तत्र भेदः वास्तवः अभेदः आरोपितः तर्हि जाति व्यक्त्योर्मध्ये तादात्म्यं वर्तते वस्तुतः जाति व्यक्त्योर्मध्ये भेदः वास्तवः अभेदः अध्यस्तः इति वैयाकरण रीति इदानीं न्याय रीतिम् अनुसृत्य विचारं कुर्मः भूतले विशेष्यता सा विशेष्यता अपि तथा वक्तुं शक्यते वा कुत्र प्रत्येकं पर्याप्तं समुदाये पर्याप्तं भवति विशेष्यता वर्तते सा विशेष्यता भूतलत्वेपि अस्ति भूतलेपि अस्ति इदानीं भूतलत्वं भूतलस्य अवयवत्वेन परिमितं वर्तते नास्ति खलु न हि प्रत्येकम् इत्युक्ते प्रत्येकम् अवयवे पर्याप्तं न हि प्रत्येकम् इत्युक्ते अवयवे अपर्याप्तं पर्याप्तिसम्बन्धेन समुदाये तिष्ठति यदि भूतलं वर्तते एतत् भूतलमस्ति पश्यन्तु अत्र घटः वर्तते इस भूतल का पूरा माप 2 स्क्वायर लंबा 2 स्क्वायर चौड़ा आधा कर दे तो ये 1 स्क्वायर लंबा आधा आधा हो गया इस पूरे भूतल में घट है यदि वह विशेष्यता पर्याप्ति संबंधेन इसमें भी नहीं रहेगी इसमें भी नहीं रहेगी तो घटनिष्ठ प्रकारता निरूपित विशेष्यता पर्याप्ति संबंधेन भूतलनिष्ठा इति वक्तुं न शक्यते एवं खलु अतः इदानीं जगदीशतर्कालङ्कारमध्ये किं समाधानं दातव्यम् इति किञ्चित् निरूपयामि इदानीम् उभयाभावस्थले भेद घट उभय अभाव अत्र प्रतियोगितापि त्रिषु स्थलेषु वर्तते एवञ्च अवच्छेदकतापि त्रिषु स्थलेषु अस्ति अत्र जगदीशतर्कालङ्कारमतं स्वीकुर्मः भेदत्वेपि पर्याप्ति सम्बन्धेन अवच्छेदकता वर्तते घटत्वेपि अस्ति एवञ्च उभयत्वेपि पर्याप्ति सम्बन्धेन अवच्छेदकता वर्तते त्रिषु स्थलेषु अवच्छेदकता पर्याप्ति सम्बन्धेन अस्ति इति यतोहि तेषां लयेपि लौकिकं प्रमाणमस्ति अतः तद्रीत्यापि नैयायिकैः समाधानं दातव्यं तर्हि नैयायिकैः किमुच्यते यत् अस्तु अवच्छेदकता पर्याप्ति संबंधेन उभयत्र त्रिषु स्थलेषु वर्तते
किन्तु या इयं पर्याप्तिः सा पर्याप्तिः त्रिषु स्थलेषु एका एव अस्ति। सा पर्याप्तिस्तु न भिद्यते। पर्याप्तेः स्वरूप संबंध विशेष रूपत्वात्। छात्राः अवगच्छन्तु। स्वरूप संबंधश्चतुर्विधः। दैशिकः, कालिकः, विशेषण विशेष्य भावः, पर्याप्ति रूपश्च। स्वरूप संबंधः चतुर्विधः। दैशिक संबंधः, कालिक संबंधः, विशेष्य विशेषण भावः एवं च पर्याप्ति संबंधः। तर्हि अत्र त्रिषु स्थलेषु यः पर्याप्ति संबंधः वर्तते सः स्वरूप संबंध विशेष रूप एव। तस्मात् इदानीं पर्याप्तेः भेदः नास्ति। त्रिषु स्थलेषु विद्यमाना एका एव पर्याप्तिः। इदानीं त्रिषु स्थलेषु पर्याप्तिः अस्ति। इयं पर्याप्तिः स्वरूप संबंध विशेष रूपा इयं पर्याप्तिः। तस्मात् भेदः नास्ति। इत्युक्ते अत्र पर्याप्तिः इत्युक्ते प्रतियोगिता नियोगिता रूपत्वम्। अस्याः पर्याप्तेः रूपत्वं स्वरूप इत्युक्ते प्रतियोगी रूपत्वम्। अत्रापि प्रतियोगी रूपत्वम्। प्रतियोगी रूपत्वेन रूपेण तिस्रः अपि पर्याप्तयः एकविधाः एव वर्तन्ते। स्वरूप संबंधे भेदः तु वर्तते। किं किं पर्याप्तेः तु एकता अस्ति। सत्यं। त्रिषु स्थलेषु पर्याप्ति त्रिषु स्थलेषु विद्यमाना एका एव पर्याप्तिः। एवं स्वरूपं तु भिन्नं भिन्नं। स्वरूपम् इत्युक्ते स्वरूप संबंधस्य आचार्यः चत्वारः भेदाः वर्तन्ते। दैशिक, कालिक, विशेष्य विशेषण एवं च पर्याप्ति एवं खलु। तर्हि स्वरूप संबंध स्वरूप इत्यनेन स्वरूपं न अवगम्यताम्। स्वरूप इत्यनेन स्वरूप संबंधः। स्वरूप संबंधस्य चतुर्षु भेदेषु मध्ये एकः भेदः वर्तते पर्याप्त्याख्य भेदः। एवं खलु। इयं पर्याप्ति त्रिषु स्थलेषु एका एव। यथा घटत्व समवायः घटे अस्ति न वा, पटत्व समवायः घटे अस्ति न वा, एवं च समवायः एकः भिन्नो वा? एकः एव अस्ति राघवात् खलु। तर्हि अत्र पर्याप्ति एका वर्तते। अस्यां स्थितौ किम् आगतं यत् भेदत्व निष्ठा यावच्छेदकता सा पर्याप्ति संबंधेन वर्तते। तर्हि इदानीम् अवच्छेदकता प्रतियोगिक या पर्याप्ति इत्युक्ते अत्र पर्याप्ति संबंधः वर्तते। तन्निष्ठा संसर्गता अपि एकत्वावच्छिन्ना। पर्याप्ति प्रतियोगिक अवच्छेदकता प्रतियोगिक पर्याप्ति संसर्ग निष्ठा यावच्छेदकता सा अवच्छेदकता अपि एकत्वावच्छिन्ना। यतोहि अत्र यदि इयं पर्याप्ति अस्ति अत्र अवच्छेदकता वर्तते तर्हि अवच्छेदकतायाः सम्बन्धः पर्याप्ति अस्ति चेत् अस्य सम्बन्धस्य प्रतियोगी कः? अवच्छेदकता। तर्हि अयं संसर्गः आगतः खलु। तर्हि अत्रापि संसर्गनिष्ठा एका अवच्छेदकता भविष्यति। तर्हि अस्याः अवच्छेदकतायाः अवच्छेदकं रूपं किम्? एकत्वम्। एकत्वमेव। तर्हि अवच्छेदकता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपं सर्वत्रापि एकत्वं लभ्यते। एवं खलु। तर्हि इदानीं तादृशावच्छेदकता पर्याप्ति प्रतियोगितायां निवेश्यते। तथा सति किं भवति? भेद वृत्ति भेदत्व गतं यद एकत्वं तादृश एकत्वावच्छिन्ना नियोगिताक पर्याप्ति प्रतियोगी अवच्छेदकता निरूपिता या अवच्छेद्यता प्रतियोगिता निष्ठा अवच्छेद्यता तादृशावच्छेद्यता अवच्छेद्यतावत् प्रतियोगिता निरूपको अभावः इति लभ्यते। अत्र पश्यन्तु। अत्र सर्वत्रापि पर्याप्ति संबंधेन अवच्छेदकता वर्तते। इदानीं एकत्वावच्छिन्ना नियोगिताक पर्याप्ति प्रतियोगी भूत अवच्छेदकता अत्रि अस्ति। अवच्छेदकता निरूपिता प्रतियोगिता त्रिषु निष्ठा
घट भेद निष्ठा घट निष्ठा एवं च उभय निष्ठा प्रतियोगिता वर्तते। सा प्रतियोगिता यदि पर्याप्ति संबंधेन पुनः निवेशयामश्चेत् इदानीं प्रतियोगिता प्रतियोगिक पर्याप्ति अनियोगिता अवच्छेदक रूपं त्रितयगत त्रित्वं भवति, एकत्वं न भवति। तस्मात् अयमपि भेदः अस्मिन् पक्षे धर्तुं न शक्यते चेत् अनुगम प्रकारः कः जातः। इदानीं एतावत् व्याख्यानस्य अनुगम प्रकारः कः इत्युक्ते अनुगम प्रकारः इत्युक्ते शॉर्ट फॉर्म घण्टापर्यन्तम् अस्माभिः यद् विचारितं तस्य अनुगम प्रकारः कः, सारांशः कः इति चेत् अत्र सन्धिः न कृतो वर्तते छात्राणां स्पष्ट प्रतिपत्त्यर्थं भेदत्वगत एकत्व विशिष्टः अभावः भट्टाचार्याणां अभिप्रेतो वर्तते। एकत्वगत एकत्व गत एकत्व विशेषत्व विशिष्टे भेदत्वगत एकत्व विशिष्टः अभावः भेदत्वावच्छिन्न प्रतियोगिता का अभाव पदेन भट्टाचार्याणाम् अभिप्रेतो वर्तते। एकत्व वैशिष्ट्यञ्च अभावे स्वावच्छिन्नानियोगिता का पर्याप्ति प्रतियोगी अवच्छेदकता निरूपितावच्छेद्यतावत् प्रतियोगिता निरूपकत्व अयम् एकः सम्बन्धः। द्वितीयः स्वावच्छिन्नानियोगिता का पर्याप्ति प्रतियोगी अवच्छेदकता निरूपित अवच्छेद्यतावत् निरूपकता निरूपित निरूप्यतावत्व इत्युभय सम्बन्धः। इदानीं किञ्चित् लक्षणसमन्वयं कुर्मः। भेदाभावः मैं विशेष करके छात्रों से निवेदन करता हूँ, मुझे अभी जो मैं बताने जा रहा हूँ इसको समझने में मुझे बहुत कष्ट हुआ था, इसलिए मैं वो चाहता हूँ कि आप लोग उसको अच्छी तरह समझ करके रखें, जो दिक्कत न हो। इसलिए ये जो अभी मैं बताने जा रहा हूँ उसको ध्यान से सुनिएगा। क्या मैं बताने जा रहा हूँ, हम लोग भी जब गुरुजी के यहाँ पढ़े थे तो प्रतियोगिता का निरूपक अभाव होता है, ऐसा पढ़े। घटाभाव इत्युक्ते घटनिष्ठ प्रतियोगिता निरूपक अभाव। घट में रहने वाली जो प्रतियोगिता, उस प्रतियोगिता का निरूपक अभाव होता है, ऐसा ही हम लोग सभी लोग पढ़े हुए हैं। अभाव यदि निरूपक है तो अभाव में निरूपकता रहेगी, निरूप्यता अभाव में नहीं रहेगी। लेकिन व्युत्पत्तिवाद के जया टीका में जो मैं अभी ये परिष्कार करने जा रहा हूं, ये व्युत्पत्तिवाद के जया टीका में ये परिष्कार है और निरूपकता निरूपित निरूप्यतावत्व अभाव में बोधित किए हैं। तो अभाव में निरूप्यता कैसे आएगी? क्योंकि अभी तक जो पढ़े थे प्रतियोगी निरूपकत्वम अभावे, प्रतियोगिता निरूपकत्वम अभावे, प्रतियोगी निष्ठ प्रतियोगिता का निरूपक अभाव, ऐसे ही पढ़े थे। अब ये अभाव में निरूप्यता कैसे आएगी? ले जाएंगे अभाव में। अब ये भेदनिष्ठ प्रतियोगिता निरूपकत्व है अभाव में, जैसे घटाभाव इत्युक्ते घटनिष्ठ प्रतियोगिता निरूपकत्वम अभावे अस्ति चेत् घटनिष्ठ प्रतियोगिता निरूपकत्वम अभावे वर्तते चेत् अभावे अस्ति निरूपकता, प्रतियोगितायाम् अस्ति निरूप्यता। तर्हि इदानीं परिष्कारः क्रियते चेत्
घटनिष्ठ प्रतियोगितानिष्ठ निरूप्यता निरूपित निरूपकतावत्वम् अभावे इति वक्तव्यम्। इदानीम् अभावे निरूप्यता कथमस्ति? यदि किसी के पास पीडीएफ है तो जया टीका के 27 पृष्ठ में परिष्कार दिया है और इसको आप लोग जा करके विशेषण विभक्ते है अर्थः अभेदः उसमें आप लोग देख सकते हैं। अभेद प्रथमा कारक में वहां पे जो दो संबंध दिया है वो दोनों संबंध दिया हुआ है, वहीं से मैं बोल रहा हूं। लेकिन अभाव में निरूप्यता बोधित की है। मैं जो सोचा हूं समझा हूं वो आप लोगों से निवेदन कर रहा हूं, अगर अच्छा लगे तो उसको बुद्धि में रखिएगा कि अभाव भी निरूप्य होता है। एक कैसे? कौन निरूपक होता है, कौन निरूपित होता है, किस युक्ति से निश्चित करते हैं? प्रतियोगिता का निरूपक अभाव है, अभाव से निरूपित प्रतियोगिता है। क्या युक्तियां? इस प्रमाण विशेषणता विशेष्यता से निरूपित है, विशेष्यता का निरूपक विशेषणता है। किस युक्ति से, किस प्रमाण से? जिस युक्ति से, जिस प्रमाण से आप वहां निरूप्य निरूपक भाव बोधित करते हैं, उसी युक्ति और इसी प्रमाण से वैयाकरण यहां पर भी निरूप्य निरूपक भाव बोधित करेगा। वो क्या है? आकांक्षा निवर्तकत्वं निरूपकत्वं, आकांक्षा निवर्त्यत्वं निरूप्यत्वं। अभी अभाव को हमने निरूपक बनाया, प्रतियोगिता को हमने निरूप्य बनाया। प्रतियोगिता कस्य प्रतियोगिता इत्युक्ते अभावस्य प्रतियोगिता, संबंधस्य प्रतियोगिता। तर्हि प्रतियोगिता इति आकांक्षा वर्तते, आकांक्षायाः निवृत्ति केन भवति? अभावस्य इति कथनेन, संबंधस्य इति कथनेन। तर्हि आकांक्षा निवर्तकत्वम् अभावे वर्तते, संबंधे अस्ति, अतः संबंधे अभावे च प्रतियोगिता निरूपकत्वं भवति। इदानीम् आकांक्षा निवर्त्यत्वम्, इदानीम् अभावः इत्युक्ते प्रतियोगिता इत्युक्ते कस्य प्रतियोगिता? तर्हि अभावस्य प्रतियोगिता। आकांक्षा निवर्तकत्वम् अभावे वर्तते, अतः अत्र निरूपकता आगता। आकांक्षा उत्थापकत्वं यत्र भवति तत्र निरूप्यत्वम्। तर्हि आकांक्षा उत्थापकत्वं कुत्र अस्ति? प्रतियोगिता। प्रतियोगितायाम् आकांक्षा उत्थापकत्वं वर्तते। विशेषणता अत्र आकांक्षा उत्थापकत्वम् अस्ति, अतः अत्र निरूप्यत्वम्। एवञ्च यत्र विशेषणता विशेष्यता वा भवति तत्र परस्पर निरूप्य निरूपक भावः अंगीक्रियते। उभयत्रापि अस्ति। यतोहि आकांक्षा उत्थापकत्वम् आकांक्षा निवर्तकत्वम् उभयत्रापि वर्तते। गुरुत्व निरूपितं शिष्यत्वं, शिष्यत्व निरूपितं गुरुत्वं। शिष्यः इत्युक्ते कस्य शिष्यः? तर्हि इदानीम् आकांक्षा निवर्तकत्वं गुरोः अपि अस्ति। गुरुः इत्युक्ते कस्य गुरुः? तर्हि आकांक्षा निवर्तकत्वं शिष्येऽपि वर्तते। तस्मात् उभयत्रापि निरूप्य निरूपक भावः अस्माभिः अंगीक्रियते। परन्तु महोदय अभावः स्वयमेव सप्तम पदार्थान्तर्गते वर्तते। अभावः अस्ति, किन्तु इदानीं निरूप्य निरूपक भावः कथं निरूपणीयः इति प्रश्नः। तर्हि इदानीम् अभावस्य निरूपकः प्रतियोगी अपि भवति अनेन पूर्वोक्त प्रमाणेनैव। अभावः इत्युक्ते कस्य अभावः? प्रतियोगिनः अभावः। अन्यस्य अभावः न भवति खलु। अभावः इत्युक्ते कस्य अभावः? तर्हि प्रतियोगिनी निरूपकता आगता। प्रतियोगी इत्युक्ते कस्य प्रतियोगी? अभावस्य। अभावे निरूप्यता आगता। तर्हि आकांक्षा निवर्तकत्वं निरूपकत्वं, आकांक्षोत्थापकत्वं निरूप्यत्वं इति निरूप्य निरूपकयोः लक्षणम् इत्युक्ते परिचायक लक्षणम् अंगीक्रियते। तथा सति इदानीम् अभावेपि निरूप्यता वक्तुं शक्यते।
अपेक्षते। तर्हि अत्र भेदाभावः इत्यत्र अत्र यदि निरूप्यता वर्तते चेत् निरूपकता प्रतियोगिनी अस्ति, निरूपकतावच्छेदको धर्मः भेदत्वं। तर्हि इदानीं लक्षणसमन्वयं कुर्मः। एकत्वावच्छिन्नानियो पर्याप्ति संबंधः यः गृहीतः तस्य एकत्वावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगी अवच्छेदकता भेदत्वनिष्ठा अवच्छेदकता। भेदत्वनिष्ठा अवच्छेदकता, अवच्छेदकता निरूपितावच्छेद्यता, प्रतियोगिता निष्ठावच्छेद्यता, तन्निरूपकत्वम् अभावे वर्तते इति प्रथम संबंधः गतः। द्वितीयः संबंधः इदानीम् एकत्वावच्छिन्नानियोगिताक पर्याप्ति प्रतियोग्यवच्छेदकता निरूपितावच्छेद्यतावत् स्वरूप संबंधावच्छिन्न निरूपकता निरूपित निरूप्यतावत्व। इदानीं यदि प्रतियोगिनी निरूपकता आगता चेत् एकत्वावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगी अवच्छेदकता निरूपितावच्छेद्यता यथा प्रतियोगिता भवति स्म तद्वत् निरूपकता अपि जाता। इयं निरूपकता स्वरूप संबंधावच्छिन्न स्वरूप संबंधगत एकत्वावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगी भूत अवच्छेदकता निरूपिता भी इयं प्रतियोगिता निरूपकता वा वर्तते। तर्हि तादृश निरूपकता निरूपित निरूप्यतावत्वम् अभावे आगतम् इति कृत्वा अनुगतं रूपं जातम् एकत्वावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगी अवच्छेदकता निरूपितावच्छेद्यतावत् स्वरूप संबंधगत एकत्वावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगी भूत अवच्छेदकता निरूपितावच्छेद्यतावत् प्रतियोगिता निरूपकत्वं प्रथम संबंधः। द्वितीयः संबंधः एकत्वावच्छिन्नानियोगिताक पर्याप्ति प्रतियोगी भूत अवच्छेदकता निरूपितावच्छेद्यतावती या निरूपकता तन्निरूपित निरूप्यतावत्व इत्युभय संबंधेन एतादृशः अभावः अप्रसिद्धो वर्तते इति कृत्वा अभेदस्य भेदत्वावच्छिन्नाभावः अयम् अर्थः कर्तुं न शक्यते। अर्थात् भेदत्वगत एकत्व विशिष्टः अभावः अभेदपदस्य स च अर्थः अप्रसिद्धः, तस्मात् अयम् अर्थः कर्तुं न शक्यते। यदि यत्किञ्चित् भेदाभावः अभेदपदस्य अर्थः तदानीं नीलेऽपि घटे घटो न नीलः इति प्रयोगापत्तिः स्यात् इति व्युत्पत्तिवादे भट्टाचार्यैः एव उपन्यस्तं। तस्मात् यत्किञ्चित् प्रतियोगिक भेदः अभेदपदस्य न अर्थः, भेदत्वावच्छिन्न प्रतियोगिताका अभावः अपि अभेदपदस्य अर्थः न, तर्हि अभेदपदस्य कः अर्थः इति चेत् भट्टाचार्यैः अभेदस्तादात्म्यं तच्च स्ववृत्ति असाधारणो धर्मः असाधारण्यञ्च एकमात्र वृत्तिः स च भेद विशिष्टान्यत्वं भेद वैशिष्ट्यञ्च स्वप्रतियोगी सामानाधिकरण्य स्वसामानाधिकरण्य इत्युभय संबन्धेन इति विशेषण विभक्तेः यः अर्थः अभेदः तस्य स्वरूपं भट्टाचार्यैः प्रदत्तं। तत् यदि गुरूणाम् आज्ञा भविष्यति चेत् श्वः पुनः अग्रिमसत्रे अहं संक्षेपे हिमखण्डे जलाभावः इति वक्तुं कथं शक्यते? हिमखण्डे जलाभावः। इदानीं हिमखण्डे भवतां जलस्य प्रतीतिः भवति न वा? भवति। जलम् इत्युक्ते शीतवत्वं समवाय संबंधेन शीतवत्वं जलमस्ति खलु। इदानीं जलाभावं प्रति संयोगेन जलस्य प्रतियोगिनः वृत्तित्वं प्रतिबन्धकं वर्तते। यत्र संयोग संबंधेन जलं तिष्ठति तत्र
स्वरूप संबंधेन जलाभावः स्थातुं न शक्नोति तर्हि हिमखण्डे जलं संयोगेन अस्ति न वा अस्ति एव अतः तत्र संयोगः जलाभावः स्थातुं न शक्नोति तस्मात् हिमखण्डे जलाभावः इयं प्रतीतिः अप्रमात्मिका वर्तते एकापि जिज्ञासा a plus जो b a स्क्वायर होगा b स्क्वायर एवमेव भवति यदि वयत्र पर्याप्ति रूपेण पर्याप्ति पर्याप्ति मध्ये आगच्छति a plus b इत्यस्य पुनश्च वयं होल स्क्वायर कुर्मः होल गणितीय तत्र मैथमेटिक्स प्रक्रिया एतादृशी भवति अधिका विरोधः मम जिज्ञासा वर्तते अधिकं न जानामि इदानीं यदि होल स्क्वायर कर्तव्यमस्ति a स्क्वायर प्लस 2a स्क्वायर प्लस 2a वदामि c मध्ये आगच्छति न सत्यम् इदानीं a प्लस b इत्यस्य यदि होल स्क्वायर एव अपेक्षितः चेत् इदानीं कालः दीयतां मयापि अवच्छेदकतात्व पर्याप्ति अवच्छेदकतायां दोषं दद्मः तत् परिष्काराय इदानीं तु अवच्छेदकता पर्याप्ति निवेशिता खलु इदानीम् अवच्छेदकतात्व पर्याप्ति अपि निवेश्यते कथमिति चेत् इदानीं निरूपयितुं शक्यते अभेदस्तादात्म्यं तच्च स्ववृत्ति असाधारणो धर्मः मैथमेटिक्स आ गया तो क्वेश्चन दूसरा इदानीम् अभेदस्तादात्म्यं तच्च स्ववृत्ति असाधारणो तस्य यदि एकमात्र वृत्ति धर्मः अयम् अर्थस्य तर्हि इदानीम् एकमात्र वृत्ति इत्यस्य अर्थः एकवृत्तित्वे सति एक इतर अवृत्तित्वं तदा अप्रसिद्धिः यतोहि एकत्वं केवलान्वयी धर्मः वर्तते एक इतर इत्यस्य अप्रसिद्धत्वेन एक इतर अवृत्तित्वमपि अप्रसिद्धम् इति कृत्वा भट्टाचार्यैः परिष्कारः कृतः भेद विशिष्टः यः धर्मः तदन्यत्वम् इदानीम् एकमात्र वृत्ति धर्मः समन्वयः क्रियते घटभेदः नीलघट भेदः नीलघट भेदस्य वैशिष्ट्यं घटत्वे उच्यते घटत्वे उच्यते कथम् इदानीं नीलघट भेदः पीतघटे भवति पीतघटभेदः नीलघटे तर्हि इदानीं द्वौ घटौ स्तः एकः अयं घटः एकः अयं घटः अत्र अयं नीलघटः वर्तते तर्हि नीलघटभेदः इदानीं पीतघटे अस्ति न वा तर्हि स्वसामानाधिकरण्य स्वपदेन नीलघटभेदः गृहीतः इदानीं नीलघटभेदाधिकरणं पीतघटः तत्सामानाधिकरण्यं घटत्वे वर्तते इति प्रथम संबंधेन स्वसामानाधिकरण्य रूप प्रथम संबंधेन नीलघट विशिष्टं घटत्वं जातम् द्वितीयः संबंधः वर्तते स्वप्रतियोगी सामानाधिकरण्य नीलघट भेदस्य प्रतियोगी वर्तते नीलघटः तन्निरूपित वृत्तित्वमपि घटत्वे वर्तते इति कृत्वा स्वप्रतियोगी सामानाधिकरण्य स्वसामानाधिकरण्य इत्युभय संबंधेन नीलघट भेद विशिष्टं घटत्वं तदन्यत्वं तद्व्यक्तित्वे वर्तते अतः घटत्वान्यत्वं तद्व्यक्तित्वे घट तद्व्यक्तित्वे वर्तते इति कृत्वा तद्व्यक्तित्वमेव विशेषण विभक्तेः अर्थः नीलो घटः इत्यत्र नीलघट व्यक्तिनिष्ठ तद्व्यक्तित्ववान् घटः अयमेव बोधः सर्वत्रापि तादृशस्थले तथा एव एवञ्च इदानीं विशेषण विभक्तेः अर्थः तद्व्यक्तित्वरूपः अर्थः विशेषण विभक्तेः अर्थः इति मूले भट्टाचार्यैः तादात्म्य इत्यस्य परिष्कारः कृतः तदुपरि पुनः अन्यैः दार्शनिकैः तादात्म्यस्य एतत् स्वरूपं न सम्भवति
इति महान् कोलाहलः कृतो वर्तते। एवञ्च तत्र अन्तिमं यत् समाधानं प्रदत्तं तत् लिखितपुस्तकेषु प्रायः सः पाठः त्रुटितः अस्ति। तदहं श्वः अहं पुस्तकम् आनीय भवद्भ्यः दास्यामि, भवन्तः अपि पश्यन्तु। प्रायः टीकायां यः चरमः निष्कर्षः लिखितः तत्र सम्पादकस्य दोषवशात् सः पाठः त्रुटितः वर्तते। संशोधनं विना तस्य समन्वयः कर्तुं न शक्यते इति अहं विभावयामि। भवन्तः विद्वांसः अपि यदि यत्नं कुर्वन्ति चेत् कुर्वन्तु, किन्तु मया तु महान् यत्नः कृतः, किन्तु संशोधनं विना तस्य आयोजनं कर्तुं मया न शक्तं। तस्मात् अग्रिम सत्रे गुरुचरणानाम् आज्ञया सः पक्षः मया निरूपयिष्यते। अत्र एतावदेव उक्त्वा गुरुचरणानां चरणारविन्दौ